नमो नमः। सर्वेभ्यो नमः। रामाय रामभद्राय रामचंद्राय वेधसे रघुनाथाय नाथाय सीतायाः पतये नमः। प्रायः श्रूयते इति अहं मन्ये। अस्तु। भगवतः श्रीरामभद्रस्य गुणानुभवक्रमे अद्य धर्मज्ञत्वरूपं गुणम् अनुभवामः। अतः यः क्रमः महर्षे वाल्मीकेः प्रश्नक्रमः, तेनैव क्रमेण वयमपि अनुक्रम्स्यामः। कोऽन्वस्मिन् साम्प्रतं लोके गुणवान् कश्च वीर्यवान् इति पृष्टं। तत्र गुणवत्वं किम्? सौशील्यरूपं गुणवत्वम् इत्युक्तं पूर्वस्मिन् पर्याये। ततः पूर्वमेव वीर्यवत्ताख्यः गुणः अनुभूतः। अद्य वयं धर्मज्ञत्वं किम् इति इदानीं वक्तव्यम्। ततः पूर्वं धर्मो नाम कः इति ज्ञातव्यम्। वयं पश्यामः तावत् धर्मशब्दः अनेकत्र प्रयुज्यते। धर्मस्य विविधाः प्रकाराः भवन्ति। देहधर्मः भिन्नः, मनोधर्मः भिन्नः, कुटुम्बधर्मः भिन्नः, समाजधर्मः, देशधर्मः, सर्वोपि धर्मः भिन्नः वर्तते। देहधर्मे अपि ग्रीष्मऋतौ यः देहधर्मः, शीतऋतौ तद्भिन्नः एव देहधर्मः। बालस्य देहधर्मः भिन्नः, वृद्धस्य देहधर्मः भिन्नः। परन्तु वस्तुतः धर्मशब्दः यदा वयं रामायणादिषु शास्त्रेषु वा धर्मशब्दः अस्माभिः दृश्यते, तत्र विद्यमानस्य धर्मशब्दस्य कः अर्थः? अदृष्टरूपमेव कञ्चिदर्थम् आदाय निमित्तीकृत्य धर्मशब्दः प्रयुज्यते। आत्मानम् अधि आत्मविषये प्रयुज्यमानः धर्मशब्दः नितरां भिन्नः। कः सः धर्मः? धर्मशब्दस्य वास्तविकः अर्थः कः? धर्मशब्दस्य अर्थः साधनम्, उपायः इत्येव। कथं ज्ञायते? महर्षिणा गौतमेन न्यायसूत्रे यतोऽभ्युदयनिःश्रेयससिद्धिः सधर्मः इति परमानुग्रहपूर्वकं सूत्रितं। यतो अभ्युदयनिःश्रेयससिद्धिः, यतः इत्यत्र तसिल् प्रत्ययेन हेत्वर्थकेन साधनत्वं धर्मे अवबोधितं। यतः अभ्युदयनिःश्रेयसयोः सिद्धिः भवति, यतः फलसिद्धिः सधर्मः। अतः फलसाधनत्वं धर्मस्य आयातं गौतमसूत्रानुसारं। तथैव मीमांसकैरपि किमुच्यते? धर्ममीमांसकैरपि वेदबोधित इष्टसाधनताकः धर्मः, इष्टसाधनतावान् धर्मः, साधनतावान् धर्मः इति उच्यते। अतः साधनमेव धर्मः भवति इति आयातं। यत्फलम् अस्माभिः दृष्टैः प्रयत्नैः साधयितुं न शक्यते, अदृष्टम् उपजीव्य एव तत्फलम् अस्माभिः साधयितुं शक्यते, तस्य फलस्य अदृष्टद्वारा साधनभूतं यत् स सर्वोऽपि धर्मः। यथा यज्ञः, यागः स्वर्गरूपस्य फलस्य अदृष्टद्वारा साधकः, अतः यागो धर्मः। पुत्रेष्टियज्ञः, पुत्रेष्टिः इष्टिः वर्तते, यज्ञः नास्ति। सा इष्टिः अदृष्टद्वारा पुत्ररूपं फलं साधयति इति कृत्वा पुत्रेष्टिरपि धर्मः। एवं शास्त्रेण विहितं चेत्, अस्माकम् इष्टं साधयति चेत् तद् विहितम् इष्टसाधकं धर्मशब्देन वाच्यं भवति इति सामान्यरूपेण ज्ञातुं शक्यते। अत्र पुनः मीमांसकैः महान् विचारः क्रियते एव।
धर्मशब्दः साधनपरः। अस्तु धर्म, परन्तु श्रीरामायणे भगवता वाल्मीकिना यत् पृच्छ्यते धर्मज्ञश्च कः इति रामभद्रं मनसि कृत्य, भगवतो रामचन्द्रस्य धर्मः कः स्यात्, तेन साधनीयं किं स्यात्, अप्राप्तं खलु साधनीयं, प्राप्यं खलु साधनीयं, तस्य तु भगवतः प्राप्तव्यं किमपि नास्ति, अप्राप्तं किमपि नास्ति। स्वयं भगवान् वदति एव, मम किमपि प्राप्तव्यं नास्ति, अप्राप्तं किमपि नास्ति इति। अतः साधनं तस्य किमर्थम् अपेक्ष्यते, तस्य साधनं किं संभवेत् इति प्रथमतः विचारणीयम्। अनन्तरं भगवतः धर्मज्ञताख्यागुणः अस्माभिः अनुभवितुं शक्यते। भगवतः कृते साधनं साध्यं किं भवेत् इति। सः परमानन्दमूर्तिः अवाप्तसमस्तकामः इति जोघुष्यते, उपश्लोक्यते शास्त्रेषु। अवाप्तसमस्तकामस्य तस्य काम्यं किञ्चिदपि नास्ति, तत्सिद्धं, तदङ्गीक्रियते। परन्तु सः सर्वजगत्स्वामी वर्तते, तस्य स्वम् इदं सर्वं जगत्, तस्य सम्पत्तिः इदं सर्वं जगत्। स्वकीयायाः सम्पत्तेः रक्षणं स्वामिनः कार्यं, तस्य दायित्वं भवति स्वामिनः। अत्र भगवतः स्वभूते अस्मिन् जगति वर्गद्वयं, चिद्वर्गः एकः, अचिद्वर्गः एकः। अचिद्वर्गस्य रक्षणं भगवता कर्तव्यमेव इति नास्ति। अतः अचित् स्वयमेव रक्षा अपेक्षा विहीनम्, अचित्वादेव ज्ञानरहितत्वादेव रक्षा अपेक्षा विहीनस्य अचितः रक्षणं पार्थक्येन न करणीयम्। रक्षापेक्षा कस्य वर्तते, चितां वर्तते, जीवात्मनां वर्तते। संसारे बद्धानां जीवानां मम रक्षा भवतु इति रक्षा अपेक्षा वर्तते। रक्षापेक्षिणाम् अमीषां जीवानाम् अपेक्षाम् अनु भगवान् रक्षां कुर्यात्। कुतः कुर्यात्, यतः जीववर्गः, जगदन्तर्गतः जीववर्गः भगवतः स्वकोटौ आयाति, सम्पत्तिकोटौ आयाति। भगवतः सम्पत्तिभूतः जीववर्गः। अतः स्वामिनः इदं कर्तव्यं सम्पत्तेः रक्षणं। तेन किं भवति, सम्पत्तेः रक्षणेन स्वामित्वस्यापि रक्षा भवति। यः स्वकीयं सम्पत्तिं न रक्षेत् सः स्वामित्वरूपं गुणमपि रक्षितुं न पारयेत्। अतः स्वकीयस्य स्वामित्वस्य रक्षणाय अपि भगवता जीववर्गो रक्षणीयः, जीववर्गस्य रक्षा करणीया। अतः भगवतः एकमेव साध्यं वर्तते, अमीषां जीवानां रक्षा भवतु इति। जीवानां रक्षैव भगवतः साध्यं। तत्र साधनं किम् इति इदानीं द्रष्टव्यम्। जीवानां रक्षणे साधनं जीवैः अस्माभिः बहुभिः बहुधा उच्यते। अत्रैव भगवतः वाल्मीकेः वैलक्षण्यम् अत्रैव प्रतीयते। वाल्मीकिप्रोक्तमेव शास्त्रं, श्रीरामायणमेव शास्त्रम्। अतः एव वेदः प्राचेतसादासीत् साक्षात् रामायणात्मना इति अत एव जोघुष्यते। सर्वैरपि जीवरक्षा कथं भवति इति अन्यासु स्मृतिषु धर्मशास्त्रग्रन्थेषु अन्येषु किं प्रतिपाद्यते। जीवः तपस्यां कुर्यात्, व्रतादिकं कुर्यात्, ज्ञानयोगं कर्मयोगं भक्तियोगम् एतदनुष्ठानं तदनुष्ठानं कुर्यात्, ततः तस्य रक्षा भवति इति इतराणि शास्त्राणि कथयन्ति। परन्तु श्रीमद्रामायणशास्त्रं किं प्रकटयति, किं कथयति। सम्पत्तेः रक्षाभारः सम्पत्तेः नास्ति, सम्पत्तेः रक्षाभारः स्वामिनः वर्तते। तस्य खलु धर्मः जीवरक्षा, भगवतः खलु धर्मः। अतः धर्मज्ञता तत्र अस्ति। कथं सः रक्षति तर्हि, भगवतः धर्मः कः
जीवरक्षणं साध्यं किं निमित्तीकृत्य सः रक्षति, कथं सः रक्षितुं प्रभवति, यागं कृत्वा स्वर्गं प्राप्तुं यथा प्रभवति यागकामः स्वर्गकामः क्षम्यतां स्वर्गकामः, पुत्रकामः पुत्रेष्ट्या पुत्रं प्राप्तुं प्रभवति, वृष्टिकामः कारीरीष्ट्या वृष्टिं प्राप्तुं प्रभवति, तथैव जीवरक्षाकामः सर्वेश्वरः केन साधनेन जीवान् रक्षितुं प्रभवति इति प्रश्नः। अस्य प्रश्नस्य उत्तरं भगवती देवी सीता ददाति। सुन्दरकाण्डे श्री हनुमता यदा परिचयो जातः देव्याः तदानीं देवी किं कथयति, आनृशंस्यं परो धर्मः त्वत्त एव मया श्रुतः इति स्वकीय सन्देशकथनवेलायां कथयति। हे हनुमन्, इमं सन्देशं भगवन्तं प्रापय। सन्देशः कः? तत्र महान् सन्देशः, तत्र एकमिदं वाक्यम्, आनृशंस्यं परो धर्मः त्वत्त एव मया श्रुतः। हे रघुवीर, त्वत्त एव मया अयं परो धर्मः इति श्रुतः। अयमेव भगवतः परो धर्मः इति। आनृशंस्यं नाम किम्? इदानीम् आनृशंस्यम् इति शब्दस्य अर्थज्ञानात् पूर्वम् अनृशंसः कः भवति इति ज्ञातव्यम्। अनृशंसः कः भवति इति ज्ञानात् पूर्वं नृशंसः कः भवति इति ज्ञातव्यम्। इदानीं नृशंसः कः इति उच्यते, यः परान् पीडितान् दृष्ट्वा सुखं प्राप्नोति, परेषु खिद्यमानेषु क्लिश्यमानेषु ताम्यत्सु पीडितेषु यः अधिकाधिकम् उत्तरोत्तरम् अभिवृद्ध आनन्दवान् भवति सः नृशंसः। परपीडया यः आनन्दं प्राप्नोति सः नृशंसः। एतद् गुणविरोधिगुणवान् अनृशंसः नाम परेषां पीडां दृष्ट्वा यः स्वयं पीडाम् अनुभवति, स्वस्याः पीडायाः निमित्तं किमपि नास्ति, तथापि परपीडां वीक्ष्यैव स्वयं पीडाम् अनुभवति चेत् सः अनृशंसः इति उच्यते। अयं गुणः अनृशंसः अयं पुरुषः अनृशंसः भवति, तस्मिन् विद्यमानः अयं गुणः आनृशंस्यम् इति उच्यते। इदानीम् आनृशंस्यं दयाविशेषः इति सिद्धं। दया एव आनृशंस्यम् इति आयातं। तत्र दयायाः बहवो भेदाः। एका दया भवति परदुःख असहिष्णुत्वरूपा दया, परेषां दुःखं न सह्यते, सापि दया एव। अपरा दया भवति परदुःखनिराचिकीर्षा, परेषां दुःखं दृष्ट्वा तस्य असहनं ततः परं तन्निराचिकीर्षा इति अधिकतरस्तरः। ततोपि उत्कृष्टा दया भवति परदुःखदुःखित्वरूपा दया, आनृशंस्यम् इति दया इति या दया वर्तते सा अत्युत्कृष्टस्वरूपा। दया एव आनृशंस्यमेव भगवतः परमो धर्मः। इदानीं परदुःखदुःखित्वं भगवतः अस्ति वा? भगवान् परेषां दुःखम्, अस्माकं दुःखं वीक्ष्य भगवान् स्वयं दुःख्यति वा इति विचारणीयम्। इदं तावत् रामायणे एव वर्तते। यदा चक्रवर्ती महाराजः दशरथः सभाम् आहूय सर्वानपि सभासदः वदति, अहमिदानीं वृद्धो जातः, रामभद्रस्य अभिषेकं चिकीर्षामि, अहं सेवानिवृत्तः बुभूषामि इति कथयति। तदा सर्वापि सभा सकोलाहलम् एकेनैव स्वरेण इच्छामो हि महाबाहुं। वयं रामम् इच्छामः अवश्यं, रामः अवश्यं यौवराज्यपदे अभिषेक्तव्यः। गजेन महता यान्तं रामं छत्रावृताननं। यस्मिन् गजे भवान् सञ्चरति, राजगजः गजराजः शत्रुञ्जयो नामकः यः वर्तते राज्ञः गजः, तस्मिन् गजे भगवन्तं रामचन्द्रं वयं द्रष्टुमिच्छामः। छत्रावृताननं, राजच्छत्रेण आवृतशिरसं
रामभद्रं द्रष्टुमिच्छामः इति वदन्ति सर्वेपि जनाः। तत्र वोट् एकमपि वोट् रामभद्रविरुद्धं न गतं। लोकतन्त्रमर्यादयापि राजा रामचन्द्रः, राजतन्त्रमर्यादयापि राजा रामचन्द्रः इदानीं राज्ञा चितः, लोकैरपि ऐकमत्येन एकवाक्येन चितः भगवान् रामचन्द्रः। तदानीं सर्वेषामपि जनानाम् इमां वाणीं श्रुत्वा दशरथः कथयति, भवन्तः सर्वेपि एकेन स्वरेण सद्यः एव रामम् एव राजानं द्रष्टुमिच्छन्ति। मम राज्ये भवतां सौख्यं न्यूनमासीत् वा? मया भवताम् आराधनं सम्यक् न कृतं वा इति पृच्छति महाराजः। चक्रवर्ती तत्र रामायणे वर्तते द्वितीये सर्गे, द्वितीये तृतीये वा अयोध्याकाण्डे। तदानीं जनाः वदन्ति एवं नास्ति, भवतः राज्ये वयं परमसुखिताः एव आस्म, परन्तु रामभद्रस्य गुणाः एव तादृशाः। बहवो नृपकल्याणगुणाः पुत्रस्य सन्ति ते। हे नृप, तव पुत्रस्य बहवः कल्याणगुणाः सन्ति, एकः गुणः न इति कथयन्तः अयोध्यकाः बहून् गुणान् गणयन्तः एकं गुणम् उक्तवन्तः, व्यसनेषु मनुष्याणां भृशं भवति दुःखितः, उत्सवेषु च सर्वेषु पितेव परितुष्यति। अत्र मनुष्याणां व्यसनेषु दुःखेषु स्वयं भृशं दुःखितः भवति इति अयं गुणः, परदुःखदुःखित्वं गुणः इति अयोध्यकानां मतम्। एतच्च मतं भगवता वाल्मीकिना अपि संस्तुतम्, अङ्गीकृतं। स्वयं भगवतः वाल्मीकेः मतेन अयं गुणः वर्तते। अस्मिन् श्लोके किम् उच्यते, उत्सवेषु च सर्वेषु पितेव परितुष्यति इति। कस्यचित् गृहे उत्सवः भवति चेत् श्रेयः प्राप्तिः, उत्सवशब्दस्य अर्थः श्रेयः प्राप्तिः। कस्यचित् पुत्रः महतीं पदवीम् अवाप्तवान्, कश्चित् राज्ञः परमप्रियः जातः, पारितोषिकं लब्धवान्, कथमपि श्रेयः प्राप्तिः भवति चेत् तत्र पिता इव अपरे तावत् सर्वेपि असूयाक्रान्ताः भवेयुः। सर्वोऽपि जनः लोके भ्रातापि असूयया आक्रान्तो भवति यदि विवेकी नास्ति चेत्। पिता एव लोके, माता पिता पितरौ एव लोके पुत्रस्य श्रेयः दृष्ट्वा सन्तुष्टौ भवतः। पितरौ विहाय सर्वोऽपि जनः असूयागन्धेन, महती असूया नास्ति चेदपि असूयागन्धेन संस्पृष्टः भवति यदि सः महापुरुषः नास्ति चेत्। अतः पितेव परितुष्यति इति अत्र दत्तम्, उपमानं दत्तं। परन्तु व्यसनेषु मनुष्याणां भृशं भवति दुःखितः इति तु न दत्तम्। अत्र उपमानमेव नास्ति। भगवता वाल्मीकिना एव एवं कर्तुं शक्यते। यत्र उपमानं देयं तत्र दीयते, यत्र उपमानं न देयं तत्र न दीयते। कुतः न दीयते तत्र? यतः मम पादवेदना भवति चेत् अन्येन ओहो तव पादवेदना अस्ति इति शोकः प्रकटीक्रियते, परन्तु वेदना तु अनुभवितुं न शक्यते। मया पीडा अनुभूयते चेत् तेन पीडा तथैव अनुभवितुं न शक्यते। अनुमातुं शक्येत। घायल की गति घायल जाने, भगवन् मीरादेवी मीराबाई उक्तवती। परन्तु अस्य रामभद्रस्य स्वभावः कीदृशः? परस्य दुःखं दृष्ट्वा ततोपि दुःखी भवति, भृशं भवति दुःखितः। व्यसनेषु मनुष्याणामिति परदुःखापेक्षयापि अधिकं दुःखम् अस्य जायते इति। अतः अत्र उपमानमेव न दत्तम्। उत्सवेषु च सर्वेषु पितेव परितुष्यति इत्यत्र उपमानं दत्तम्। अस्तु, अत्र किमर्थमिदमुक्तं? भगवतः रामभद्रस्य परदुःखदुःखित्वम् इति गुणः वर्तते इति कथयितुम् इदमुक्तम्। आनृशंस्यं वर्तते इति कथयितुम् इदमुक्तम्। अत एव भगवतः नामसहस्राध्याये विश्वं विष्णुर्वषट्कारः इति प्रारभ्यते। तत्र विकर्ता इति किञ्चित् नाम भगवतः। तन्नाम विवरणावसरे पराशरभट्टार्यैः भगवद्गुणदर्पणाख्ये भाष्ये किमुक्तम्? आश्रितजन
दुःखम् असहमानः स्वयं विकर्ता विकृतो भवति इत्यर्थः व्याख्यातः। अतः आश्रितजनदुःखेन भगवान् अपि दुःखी भवति, आनृशंस्यं भगवती वर्तते। अतः आनृशंसस्यैव गुणस्य विवरणम् एवं वक्तुं शक्यते। तस्य दयायाः कृते बहवः शब्दाः संस्कृते प्रसिद्धाः। कारुण्यं, करुणाघृणा, कृपा, दया, अनुकम्पा स्यादनुक्रोशोऽपि, एवम् एतावन्ति एव नामानि तत्र अमरकोशे पठितानि। अत्र बहुषु नामसु अनुकम्पा इति एकं नाम। कः अर्थः? आनृशंस्यमेव अर्थः। कथं? गमनं कश्चित् करोति, तस्य तत् अनुसारेण तत् पृष्ठतः कश्चित् गच्छति चेत् तेन अनुगमनं क्रियते इति उच्यते। कश्चित् सरति, तदनुसारेण कश्चित् तत् पृष्ठतः सरति चेत् अनुसरणं क्रियते इति उच्यते। एवं कश्चित् दुःखेन कम्पते, तत् अनुसृत्य अन्यस्यापि हृदये कम्पः जायते चेत् सा एव कम्पः अनुकम्पा इति, अनुकम्पनम् इति उच्यते। परदुःखदुःखित्वम् इति दयायाः स्वरूपम्। यम् उत्कृष्टा दया, दयायाः तिस्रः कोट्यः उक्तः। परदुःखसहिष्णुत्वं, परदुःखनिराचिकीर्षा, परदुःखदुःखित्वम् इति। इदानीम् अस्माकं मनसि कश्चित् संशयः भवति। यद्यपि एतावता किमुक्तं, भगवतः परदुःखदुःखित्वरूप उत्कृष्टा दया वर्तते इति उक्तं। व्यसनेषु मनुष्याणां भृशं भवति दुःखितः इति वाल्मीकिरामायणानुसारं, पुनश्च विकर्ता इति भगवन् नाम भाष्य अनुसारं भगवतः परदुःखदुःखित्वरूपा दया वर्तते इति उक्तम्, अङ्गीक्रियते। परन्तु अत्र अस्माकं संशयः जागृयात्, कुतः भगवान् परेषां दुःखेषु दुःखी भवति? भगवान् समस्तकल्याणगुणात्मकः वर्तते, समस्तदोषप्रतिभटः वर्तते। यथा उदिते भगवति गभस्तिमालिनी तमो लेशः अपि स्थातुं न प्रभवति, तथैव परमानन्दस्वरूपे भगवति दुःखलेशः अपि स्थातुं न प्रभवति। कथं दुःखगन्धः अपि तत्र नास्ति, सः दुःखी भवति इति कथं सम्भवेत्? तत्र भगवती दोषः नागच्छति वा? भगवतः लिङ्गद्वयं चिह्नद्वयं, सर्वकल्याणगुण समस्तकल्याणगुणात्मकत्वं, सर्वदोषप्रतिभटत्वम् इति उभयलिङ्गत्वं भगवतः। तद् भगवती दोषः कथम् उच्यते? यद्यपि वाल्मीकिरामायणतः स्पष्टं भृशं भवति दुःखितः इति, परन्तु अस्याः शङ्कायाः किं समाधानं स्यात् इति अत्र किं वक्तुं शक्यते? दुःखं द्विविधम्। दुःखस्य वर्गद्वयं। स्वार्थहानि भयेन जायमानमेकं दुःखं, परार्थहान्या जातम् अपरं दुःखं। स्वार्थहान्या यत् दुःखं जायते तत् हेयकोटिप्रविष्टं, परार्थहान्या जायमानं यत् दुःखं तत् हेयकोटिप्रविष्टं न, तद् गुणकोटिप्रविष्टम्। अतः एव भगवान् यदा राज्यच्युतः भवति, महाराजो चक्रवर्ती महाराजः दशरथः वनं गन्तुम् आदिशति, तदा भगवतः स्वल्पाप्याकारविक्रिया न दृष्टा, मनस्यपि सम्भ्रमः न दृष्टः। स्वार्थहानिप्रयुक्तं दुःखं भगवति ईषदपि नास्ति। अतः भगवती तद्दुःखं नास्ति इति दोषो नास्ति। परार्थहान्या तु भगवान् दुःखी भवति, परेषां कृते दुःखी भवति। इदं तावत् गुणकोटिप्रविष्टं दुःखं भवति इति कृत्वा इदं दुःखम् अनुमन्यते। अतः एतादृशदुःखित्वं भगवति विद्यमानं न भगवतः गुणानाम् अपकर्षकं भवति इति ज्ञेयम्। अतः भगवति दुःखित्वम् आगतम् इति कृत्वा तस्य दोषः सञ्जातः इति न मन्तव्यम्। पुनः प्रश्नः भवति, भगवान् सर्वसमर्थः, दुःखं सञ्जातं, दुःखं भगवान् परिहरति, जीवानां दुःखं परिहरति, परिहृते दुःखे पुनः दुःखी किमर्थं भवति? यदि कश्चित् असमर्थः सः दुःखम् अनुभवति चेत्
तत् न्याय्यं तत् युज्यते। परस्य दुःखं द्रष्टुं न शक्नोति, परिहर्तुमपि न शक्नोति, अतः स्वयं दुःखी भवति। भगवान् परस्य दुःखं द्रष्टुं न शक्नोति, परिहर्तुं शक्नोति, सर्वसमर्थः सः, तर्हि किमर्थं दुःखी भवति भगवान् इत्यत्र अपि उच्यते। भगवान् तस्य दुःखं परिहरति, परिहारानन्तरं दुःखी भवति। कथं दुःखी भवति? तेन पूर्वं यद् दुःखम् अनुभूतं तत्तु अनुभूतमेव, अतः अनुभूतं दुःखं, परेण अनुभूतं दुःखं चिन्तयित्वा दुःखी भवति इति। अयं तावत् दृष्टान्तः रामायणे नोपलभ्यते। कृष्णावतारे यदा भगवान् स्वकीयां लीलां परिसमाप्य गच्छति, स्वलोकं स्वधामं पुनः गच्छति, तस्मिन् समये गच्छन् महाभारते अयं श्लोकः किं वदति? गोविन्देति यदा क्रोशत् कृष्णा मां द्वारवासिनं ऋणं प्रवृद्धमिव मे हृदयान्नापसर्पति। यदा द्यूतसभायां द्रौपदी हे द्वारकावासिन् इति माम् आक्रोशत्, तस्मिन् समये ऋणं प्रवृद्धं जातं मम। मां द्वारकावासिन् इति आह्वयत्, तद् ऋणम् एतावतापि मम हृदि शल्यमिव वर्तते, मां विध्यति तत्। द्रौपद्या यद् दुःखम् अनुभूतं तद् दुःखं तदानीं परिहृतम्, अतः परिहृतदुःखा द्रौपदी यद्यपि तथापि तया पूर्वं तु दुःखम् अनुभूतम् इति कृत्वा भगवान् दुःखम् अनुभवति। अस्तु तर्हि परेण जीवेन वा दुःखमेव कदापि नानुभवितव्यं, तथा क्रियताम्। तत्र पुनः वक्तव्यं, यस्य रक्षापेक्षा वर्तते अपेक्षानुगुणमेव भगवान् रक्षति। यस्य यादृशी अपेक्षा तादृशी एव रक्षा भवतः। यः पुत्रं वाञ्छति तं पुत्रं प्रयच्छति। अतः भक्तवर्गे चतस्रः कोट्यः आर्तो जिज्ञासुः अर्थार्थी ज्ञानी इति। यस्य यादृशी अपेक्षा तादृशीम् अपेक्षां पूरयन् भगवान् रक्षको भवति। अपेक्षा नास्ति चेत् भगवान् रक्षाम् अपि न करोति। अन्यस्मात् अपेक्षा चेत् अन्यतः एव रक्षां कारयति। यदि पतिभ्यः रक्षाम् इच्छति द्रौपदी, भगवान् स्वतः न रक्षति। द्रौपदी स्वयमेव आत्मानं रक्षितुमिच्छति चेत् तदापि भगवान् आगत्य न रक्षति, स्वतः स्वयं न रक्षति। यदा भगवन्तमेव रक्षकत्वेन वृणीते तदैव भगवान् रक्षति इति अयं शास्त्रीयसिद्धान्तः। अस्तु, इदानीं भगवतः आन्द्रशंस्यं कुत्र कुत्र दृश्यते रामायणे इति द्रष्टव्यं। वालिवधानन्तरं कश्चित् श्लोकः तारा विलपति। वालिवधानन्तरं सुग्रीवोऽपि विलपति, हा मम भ्रातः इति अनेकशः विलपति। तद्दृष्ट्वा इत्येवमार्तस्य रघुप्रवीरः श्रुत्वा वचो बाल्यनुजस्य तस्य सञ्जातबाष्पः परवीरहन्ता रामो मुहूर्तं विमना बभूव इति श्लोकः। वालिवधानन्तरं सुग्रीवशोकसमये अयं श्लोकः। स्वयं भगवानेव वालिनं जघान, परन्तु सुग्रीवस्य दुःखं दृष्ट्वा इत्येवम् आर्तस्य सुग्रीवस्य श्रुत्वा वचः, तस्य दुःखमयं वचः, दुःखप्रख्यापकं वचः श्रुत्वा रघुप्रवीरः सञ्जातबाष्पः, भगवतः हृदि एव शोकः जातः इति न, भगवतः हृदये एव विकारो जातः इति न, नेत्राभ्यामेव अश्रुबिन्दवः प्रापतन्। सञ्जातबाष्पः परवीरहन्ता रामो, यद्यपि सः परमानन्दः, रामः आनन्दमयः, रामशब्दस्य अर्थः एव आनन्दमयः इति। यद्यपि सः आनन्दमयः तथापि इदमाश्चर्यं रामो अमुहूर्तं, रामो मुहूर्तमिति न, रामो अमुहूर्तं विमना बभूव। बहुकालपर्यन्तं, बहुकालं यावत् भगवान् सुग्रीव दुःखेन विमनायमानमनाः
अभवत् इति भगवतः परदुःखदुःखित्वम् अत्र भगवता वाल्मीकिना प्रदर्शितम्। अयं श्लोकः महत्या आरभट्या व्याख्यायते रामायणज्ञैः, रामायणरहस्यज्ञैः। तत्रैव पुनः समानशोकः काकुत्स्थः सुग्रीवमिदमब्रवीत्। समानशोकः पुनः पुनः भगवान् वाल्मीकिः प्रदर्शयति। समानशोकः सुग्रीवस्य यादृशशोकः तादृश एव शोकः भगवतः अपि। पुनः सुग्रीवेणैव दीनेन दीनो भूत्वा महाबलः। वालिनः प्रेतकार्याणि स्वयं भगवान् अकारयत्। कथम् अकारयत्? सुग्रीवेणैव दीनेन दीनो भूत्वा, स्वयमपि दीनः सन् प्रेतकार्याणि अकारयत् इति तत्र वर्णितम्। अतः भगवती परदुःखदुःखित्वं वर्तते। इदं बहुत्र द्रष्टुं शक्यते। अपरः कश्चित् धर्मः भगवत्या सीतया प्रदर्शितः, भगवतः असाधारणधर्मः। तादृशधर्मज्ञत्वं भगवती वर्तते इति। कः सः धर्मः? रावणस्य कृते उपदिशन्ती भगवतः इमं धर्मम् उक्तवती भगवती सीता। विदितः स हि धर्मज्ञः। हे रावण, सः धर्मज्ञः इति विदितः। भगवतः शरणागतरक्षकत्वम् इति अपरः कश्चित् धर्मः वर्तते। तत्र शरणागतवत्सलः इति शब्दः प्रयुक्तः। वत्सलशब्दस्य अर्थः अस्माभिः अवधातव्यः। वत्सशब्दात् लच् प्रत्यये वत्सलशब्दः निष्पद्यते। तत्र च पाणिनिसूत्रं वर्तते वत्सांसाभ्यां कामबले इति। वत्सशब्दात् कामार्थे लच् प्रत्यये वत्सशब्दः, अंसशब्दात् बलार्थे द्योत्ये लच् प्रत्यये अंसलशब्दः। कः अर्थः? अधिकः कामः, अधिकः इच्छा, प्रेमाधिक्यं भवति चेत् तत्र प्रेमाधिक्यवान् वत्सलशब्देन उच्यते। यः प्रेमाधिक्यवान् सः वत्सलः इति उच्यते। यथा वत्से गौः प्रेमवती भवति। कथं प्रेमवती भवति? सद्यः प्रसूता या गौः भवति सा स्वस्य वत्सस्य शरीरोपरि विद्यमानान् दोषान् सर्वानपि स्वजिह्वयैव लेढि तत् लिहाना एव गौः वत्सस्य शरीरे विद्यमानं अमेध्यजातं सर्वं शोधयति। वत्सशरीरे विद्यमानः यः दोषः, सः दोषः गोः कृते, मातुः कृते भोग्यः भवति, लेहयोग्यः भवति। तथैव यः स्वप्रेमास्पदगतदोषानपि गुणत्वेन जानाति स एव वत्सलशब्देन उच्यते। यत्र अस्माकं प्रेम वर्तते तत्र दोषाः अपि गुणत्वेन यदि अस्माकं मनसि भायुः तदानीं वत्सलशब्देन व्यवहारः सम्भवति। भगवती एतादृशः गुणः वर्तते। भगवान् अपि वत्सलः वर्तते। यदि हे रावण, त्वं भगवतः शरणं गच्छसि, भगवन्तं शरणं गच्छसि चेत् शरणागतः त्वं भगवता अवश्यं रक्षणीयः भविष्यसि। तव रक्षणं भगवान् अवश्यं करिष्यति। यतः त्वयि विद्यमानान् दोषान् सः न पश्येत्। त्वयि विद्यमानान् दोषान् अपि सः गुणत्वेन एव पश्येत्। अतः शरणागतवत्सलत्वम् इति भगवतः अपरः धर्मः। अस्मिंश्च धर्मे देव्याः सहकारः वर्तते। यतः स्वयं देवी वदति अहं सहधर्मचारिणी, तत्र सहधर्मचारिणी वर्तते इयं। गृहस्थः यत्र यत्र धर्मवान् यं यं धर्मम् आचरति तत्र सर्वत्रापि धर्मे गृहिण्याः अपि सहकारः अपेक्ष्यते। विवाहसमये एव महाराजेन जनकेन इयं सीता मम सुता सहधर्मचरी तव इत्युपदिष्टं। भगवती जानकी सहधर्मचरी इत्युक्तम्। अतः भगवतः यः धर्मः तत्र धर्म आचरणे सहभावः भगवत्याः जानक्याः अपि वर्तते। अतः जानक्यभावे भगवान् धर्मं वस्तुतः पूरयितुम् असमर्थः भवति। यथा गृहिण्यभावे गृहस्थेन धर्मः अनुष्ठातुं न शक्यते, पूर्णतया
धर्मः विकलः भवति गृहस्थस्य गृहिण्याः असन्निधाने तथैव देव्याः असन्निधाने भगवतो रामभद्रस्यापि शरणागतरक्षणरूपो यो धर्मः सः विकलो भवति इति रामायणे द्रष्टुं शक्नुमः। विवाहात् पूर्वं भगवता ताटकावधः कृतः, भगवता मारीचनिग्रहः कृतः, सुबाहोः वधः कृतः, परन्तु विवाहात् परं कस्यापि वधो न जातः। सीतायाः विवाहानन्तरं भगवान् वनं प्रविवेश, तदानीमपि वीराधवधः भगवत्याः समक्षं नाभूत्। एकस्मात् वनात् अन्यस्मिन् वने रामं लक्ष्मणं च नीतवान् विराधः, तत्रैव वनान्तरे एव तस्य वधं कृत्वा पुनः आगच्छतां रामलक्ष्मणौ सीतासमक्षम्। अतः भगवत्याः सीतायाः समक्षं विराधवधो नाभूत्। 14 रक्षसां यानि आसन् तेषामपि रक्षसां वधः सीतायाः समक्षं नाभूत्। सीता पर्वतगुहां प्रविष्टा लक्ष्मणेन साकं, भगवान् एकाकी एव युद्धं कृत्वा सर्वानपि राक्षसान् जघान। भगवत्याः सीतायाः समक्षं महत् अपचारं कृतवान् काकासुरः जयन्तः। सोऽपि काकः भगवत्याः सन्निधानेन रक्षितः। सः शरणागतिं कृतवान् वा? वस्तुतः सः शरणागतिं न कृतवान्। अहं भगवन्तं श्री सीतारामचन्द्रं शरणं प्रपद्ये इति सः नोक्तवान्। वाचिकशरणागतिरपि नास्ति, मानसिकशरणागतिरपि नास्ति, कायिकशरणागतिः भगवत्या कारिता। किं सा पुरतः पतितं देवी वायसं पुरतः पतितं देवी धरण्यां वायसस्तदा तच्छिरः पादयोस्तस्य योजयामास जानकी। सर्वमपि त्रिलोक्याः भ्रमणं कृत्वा आगतः वायसः भगवतः अस्त्रेण आत्मानं रक्षितुम् अपारयन्। यदा तत्र पतितः तदा तस्य शिरः स्वयमेव भगवत्समक्षम् आनीय स्थापितवती भगवती जानकी। अनन्तरं किमुक्तवती? त्राहि त्राहीति भर्तारम् उवाच दयया विभुम् इति अस्य रक्षणं कर्तव्यम्, अस्य रक्षणं कर्तव्यम् इत्युक्तवती। इदानीं शरणागतिस्तेन किं कृता? वस्तुतः अहं किञ्चित् कर्तुम् असमर्थः इति स्वस्मिन् सामर्थ्य अभाव अनुसन्धानं भगवतः समक्षमेव शरणागतित्वेन भगवता अङ्गीक्रियते। कर्त्रा अहं शरणागतिं करोमि इति चिन्त्यते वा न वा, सः अन्यः प्रश्नः। परन्तु मयि सामर्थ्यं नास्ति इति भगवत्समक्षम् अनुसन्धीयते चेदेव अनेन शरणागतिः कृता इति भगवान् चिन्तयन् तस्य रक्षां करोति। तत्र च रक्षायां भगवती सहकारिणी भवति, भगवतः बलभूता भवति। यदि सा नास्ति चेत् भगवत्याः अभावे भगवान् तस्मिन् धर्मे तस्य धर्मस्य आचरणे विकलः इव भाति। अतः वाली स्वयं किं कथयति? तत्र कम्बरामायणे वर्णितं म्रियमाणः वाली भगवन्तं कथयति, इमम् अधर्मं त्वं कृतवान्, तव धर्मः मम मारणं न। कुतः कृतवान् त्वं? हे राम, हे रघुवीर, त्वया मम वधः कृतः। तत्र हेतुः एक एव। कः हेतुः? सीतायाः सान्निध्याभावः। सीतायाः अभावेन त्वम् उन्मत्तः प्रमत्तः स्वकीयं धर्मं विस्मृतवान्, अतः मां त्वम् अमारयः इति वदति वाली। अयं तावत् वालिनः युक्तिः। तत्र अनेके हेतवः सन्ति। अतः भगवती सीता रावणमपि उपदिशति। सः शरणागतवत्सलः विद्यते, अहं कथयामि, तत्समक्षं गत्वा शरणागतिं कुरु, तव रक्षा अवश्यं भविष्यति इति। सः देव्याः वचनम् अननुतिष्ठन् अन्ते भगवद्बाणेन वीरगतिं प्राप इति कथा प्रसिद्धा। इत्थं भगवतः शरणागतवत्सलत्वम् इति एकः गुणः, आमृशंस्यम् इति एकः गुणः। उभयोरपि गुणयोः धर्मज्ञत्वेन भगवान् एतादृशं स्वकीयं धर्मं जानाति, सर्वदा जानाति भगवान्। अतः धर्मज्ञः वर्तते। अयं प्रश्नः इदं द्रष्टव्यं, कोऽन्वस्मिन् साम्प्रतं लोके गुणवान् कश्च वीर्यवान् धर्मज्ञश्च कृतज्ञश्च इति प्रश्नक्रमे धर्मज्ञः कः इति प्रश्नः। उत्तरं किम् अस्ति?
भगवतः नारदस्य रक्षिता स्वस्य धर्मस्य स्वजनस्य च रक्षिता इति रक्षणं स्वस्य धर्मस्य रक्षापि स्वस्य धर्मस्य रक्षणं नाम किं स्वजनस्य रक्षणं स्वस्य धर्मस्य रक्षणं शरणागतपरिपालनं परदुःखदुःखित्वम् इति यः भगवतः धर्मः तादृशं धर्मं भगवान् जानाति आचरति च इति प्रश्नोत्तराभ्यां ज्ञातं भगवतः इमं गुणम् अत्र अस्माभिः अनुभूतम् अस्य गुणस्य उपन्यासाय अवसरं प्रदत्तवद्भ्यः संस्कृतभारत्याः जयपुरप्रान्त्य अधिकारिभ्यः सर्वेभ्यः अपि बहुशः धन्यवादान् व्याहृत्य विरमामि। धन्यवादाः, नमस्काराश्च।